न गताश्च देशे भिशते तिरङ्गे ज्योतिर्मयं चन्द्रकलावतं सम्भट्ट प्रदानाय कृपावती सोमनाथं शरणं प्रपद्ये श्रीशैलशृङ्गे शृङ्गे विविध प्रसङ्गे देशाद्य शृङ्गेऽपि सदा वसन्तं तमर्जुनम् मल्लिक नमामि संसार समुद्रेतुं भवन्तिकायां विहितावतारम् मुक्तिप्रदानाय त सज्जनानाम् अकाल मृत्युः परिरक्षणार्थं वन्दे महाकाल महासुरेशम् कावेरिका नर्मदयो हकारम्प्रदानाय सज्जनानाम् अकालमृत्योः परिरक्षणार्थं वन्दे महाकाल महासुरेश कावेरिका नर्मदयो पवित्रे समागमे सज्जन सदैव मान्धातु वसन्तं मोकारमीशं शिवमे कमीरे पूर्वोत्तरे पेट्रोलिका निधाने सदा वसन्तं गिरिजा समेतम् सुराष्ट्र सुराधित पदपद्मं श्रीवैद्यनाथं नमामि याम्य सगन्धे नगरे तिरम्ये विभूषिताङ्गम् विविधैष भोगैः सद्गतिमुक्ति प्रदमिशमेकम् श्रीरागनाथम् शरणं प्रपद्ये महाद्रिपार्श्वे चतटे रमन्तम् सम्पूज्यमानं सतत मुनीन्दैः सुरासुरैर्यक्षमहोरगाद्यः केदारमेशं शिवमेकमीडे सह्याद्रिशीर्षे विमले वसन्तम् गोदावरी देशे दर्शनात्पातकमशुनाशम् प्रयातितम् त्यम्बकमिषमे सुताम्पर्णि जलराशि योगे निबध्य सेतुं विशिखिर सङ्ख्यः श्रीरामचन्द्रेण समर्पितम् तम् रामेश्वराख्यम् नियतम् नमामित्यम् दाकिनी शाकिनी का समाजे निषेव्यमानम् पिशित शनैश्चे सदैव भीवाधिपद प्रसिद्धम् तम् शङ्करम् भक्त हितम् नमामि निषेद्यमानम् சி காசன சதை பீமாதி பத பிரம் தம் சங்கரம் மத்தம் நமாந்த மானந்த ஆனந்த கந்தம் ஹத்த பந்தம் பாரணீநா அனநா इलापुरेरम् जविशालके कोऽस्मिन् समुलसन्तम् च जगद्वरेण्यम् वन्दे महोदारकरस्वभावम् कृष्णेश्वराख्यं शरणं प्रपद्ये ज्योतिर्मयद्वादश लिङ्गकानाम् शिवात्मनाम् प्रोक्तमिदम् क्रमेण स्तोत्रम् पठित्वा मनुज्योतिभक्त्या फलं तदा लोक्य नि सम्भगेच्छैति द्वादश ज्योतिर्लिङ्गस्तोत्रम्